श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यथाग्निर्दाहिका शक्ति कृष्णे स्थिता ह्य सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो नमो महद्भ्यो गुरुभ्यः सर्वोपप्लवरहित प्रज्ञानघन प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्रुतिस्मृति पुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। एकस्मिन् दिने याज्ञवल्क्यः पुनः जनकसभां प्रति आगतवान्। आगमनकाले द्वयोः श्रेष्ठयोः समावेशो भवति चेत् अवश्यं योगक्षेमादिविचारो भवति। योगक्षेमादिविचारः जातः। योगक्षेमविचारानन्तरम् आध्यात्मिकप्रसङ्गः आरब्धः। पूर्वं प्रथमं जनकयाज्ञवल्क्ययोः संवादे कर्मविषये उपासनाविषये विचारः समीचीनः अभवत्। इतः परं याज्ञवल्क्यः जनकस्य विज्ञानं दृष्ट्वा अत्यन्तं मुग्धः सन् पृच्छति वरं वृणीष्व। जनकः तदा वदति यदा अहम् इच्छामि तदा वरं ददातु। इदानीं विद्या ब्रह्मविद्यामेव उपदिशतु। इदानीं ब्रह्मविद्यामेव उपदिशतु। कोऽपि विषय तद् आत्मवस्तुविषये एव वयं विशिष्य आत्मवस्तु अधिकृत्यैव वयं विशेषेण विचारं कुर्मः। किं वदति? श्रूयते? आं श्रूयते। आत्मवस्तु स्वीकृत्यैव विशेषेण विचारं कुर्मः। यद्वरं दातुं भवताम् इच्छा वर्तते तदनन्तरं पश्यामः इति उक्तम्। तदा जनकः एकं समीचीनं पृच्छति, किं ज्योतिरयं पुरुषः? किं ज्योतिरयं पुरुषः? पुरुषः इति लोके कः प्रसिद्धः? करणचरणाद्यवयवान् चक्षुरादि इन्द्रियैः करचरणाद्यवयवैः चक्षुरादि इन्द्रियैः संघातरूपः यः पुरुषः। अयमेव खलु पुरुषः। लोके पुरुषो नाम कः? करचरणाद्यवयवैः चक्षुरादि इन्द्रियैः संघातरूपः यः पुरुषः सः किं ज्योतिः केन ज्योतिषा व्यवहरति इति पृष्टम्। अयमेव मुख्यः प्रश्नः अत्र सम्यक् अवगन्तव्यः। किं पृच्छति? किं ज्योतिः? किं ज्योतिरयं पुरुषः? संघातो नाम किं ज्योतिरयं पुरुषः इति पृष्टे किं पुरुषशब्दस्य करचरणाद्यवयवैः चक्षुरादि इन्द्रियैः संघातः यः पुरुषः सः केन ज्योतिषा व्यवहरति। प्रश्नस्य आशयः गृहीतो वा? पुरुषो नाम करचरणाद्यवयवैः चक्षुरादि इन्द्रियैः संघातरूपः यः पुरुषः सः केन ज्योतिषा व्यवहरति इति प्रश्नस्य आशयः। कुतः ज्योतिः अन्तरा व्यवहारो न सम्भवति। अस्माकमपि सूर्योदयानन्तरमेव खलु कर्मकलापादिकं भवति। लैट् अपि सूर्य एव, तस्यैव खलु विकृतिः। सूर्योदयानन्तरमेव कर्मकलापादिषु लोकाः प्रवर्तन्ते। एवमेव अयम् अस्मिन् देहेन्द्रियसङ्घाते अपि
दर्शनं श्रवणं वदनम् इत्यादयः अनेकाः क्रियाकलापाः सन्ति। एतेषां क्रियाकलापानां मूलभूतः कश्चन किञ्चित् ज्योतिरपेक्षते। तत् किम् इति अस्माभिः लोके व्यवहारार्थं आलोकसहकारः अपेक्षते इति स्थितम्। तद्वद् अहम् अंधकारे अस्मिन्नपि शरीरे देहेन्द्रियादिसङ्घाते रूपे शरीरे दर्शनं श्रवणं मननं निधित्वेन अनेकाः क्रियाः अनुभूयन्ते। तत्र तादृशानां क्रियाकलापानां सहकारितया कश्चन किञ्चित् ज्योतिरपेक्षते। तत् किम्? इदानीं प्रश्नः एकः प्रश्नः भवति। जनकः भवदीय कथानुसारेण जनकः अत्यन्तम् आत्मविदिति ज्ञायते। आत्मविद् चेत् स्वयमेव सः ज्ञातुं प्रभवति। किमर्थं याज्ञवल्क्यं पृच्छति? जनकः अपि भगवद्गीतादिष्वपि जनकादयः अत्यन्तं संसिद्धाः इति उच्यते खलु। जनकोऽपि अत्यन्तम् आत्मविद् इत्युच्यते। जनकश्चेत् स्वयं सूक्ष्मबुद्धिवान् आत्मज्ञानवान्, तर्हि किमर्थम् आत्मज्ञानविषये याज्ञवल्क्यं पृच्छति? स्वयमेव स्वकीयम् अनुभवं परीक्षितुं प्रभवति खलु इति न चिन्तनीयम्। कुतः धर्मतत्त्वं ब्रह्मतत्त्वम् अति सूक्ष्मं वर्तते। धर्मतत्त्वम् एवं ब्रह्मतत्त्वं च सूक्ष्मं वर्तते। अतः यावन्तः सूक्ष्मबुद्धिमन्तः कियान् वा बुद्धिमान् भवतु तस्य बुद्धिः अति तैक्ष्ण्यं भवेत्, परन्तु तत्र प्रमादस्य अवकाशो वर्तते कदाचित्। परन्तु तदा एवं गुरुशिष्यभाव परम्परया उपदेश परम्परया विषयं स्वीकरोति चेत् तत्र एतादृशः दोषो नायाति इत्यभिप्रायेण स्वयं विज्ञानसम्पन्नोऽपि जनकः याज्ञवल्क्यं पृच्छति। कुतः 1% अपि दोषो न भवेत् इति धिया सः पृच्छति। झटिति इदानीं किं ज्योतिरयं पुरुषः किं ज्योतिरयं पुरुषः इत्यस्य कराचरणाद्यवयवैः चक्षुरादीन्द्रियैः सङ्घातरूपः यः पुरुषः सः केन ज्योतिषा व्यवहरति इति पृष्टे आदित्यज्योतिः सम्राट् इति होवाच। हे सम्राट्, हे सार्वभौम, जनक सार्वभौम, सूर्यः ज्योतिः इत्यवोचत्। सम्राट् इति वदति जनक सार्वभौम, सूर्य एव तज्ज्योतिः। मानवाः बाह्यम् आदित्यज्योतिः आधारीकृत्य खलु मानवाः सर्वे बाह्यम् आदित्यं ज्योतिः आधारीकृत्य स्वकीय कर्तव्यान् व्यवहरन्ति कुर्वन्ति खलु। स्वकीय व्यवहारान् व्यवहरन्ति। कीदृशान् व्यवहारान् कुर्वन्ति? सूर्यस्य प्रकाशस्य सूर्यस्य ज्योतिः यद्वर्तते तदाधारेण केचित् उपविशन्ति, केचित् स्वकीय कार्यं कुर्वन्ति, केचित् पुरं प्रति, केचित् अरण्यं प्रति तत्र गत्वा स्वकीय कर्माचरणं स्वकीयं कर्तव्यं यत् तत्सर्वं कुर्वन्ति खलु। इदं प्रसिद्धमेव अस्ति। सूर्यज्योतिः प्रातरेव खलु रात्र्यपेक्षया प्रातरेव अधिकं कुर्वन्ति। कृत्वा तत्र कार्यं समाप्य सायं यावत् गृहं प्रति निर्गच्छन्ति इति स्थितिरस्ति। इदं तत्र कोऽपि नूतनः अंशः नास्ति। परन्तु इयं सूर्यज्योतिः यद्वर्तते देहेन्द्रियादिषु अन्तर्भूतं वा व्यतिरिक्तं वा इत्युक्तौ व्यतिरिक्तमेव। सूर्यज्योतिः इदं यत् सूर्यज्योतिः देहेन्द्रियादिसङ्घातव्यतिरिक्तम्। यथा इदं सूर्यज्योतिः देहेन्द्रियादिसङ्घातया विलक्षणं तथा आत्मज्योतिरपि देहेन्द्रियादिसङ्घातापेक्षया विलक्षणम्। शरीरावयवैर्वा इन्द्रियैर्वा शरीरावयवेषु वा इन्द्रियेषु वा तद् अन्तर्भूतं न भवति। एवमेवैतत् पूज्य याज्ञवल्क्या किम् अत्र पश्यन्तु अत्र स्वारस्यं वर्तते। किं स्वारस्यं? किं पृष्टः? किं ज्योतिरयं पुरुषः इति प्रश्ने आदित्यज्योतिः सम्राट् इति होवाच। प्रथमम् आदित्यज्योतिः
परन्तु किं ज्योतिरयं पुरुषः आदित्य किं जनकः सूर्यस्य प्रकाशं स्वीकृत्य लोकाः व्यवहरन्ति इति न जानाति वा? जानाति। तत् किमर्थं प्रष्टव्यं? तद् आदित्य ज्योतिः ज्योतिरेन सः तुष्यति वा? न तुष्यति। परन्तु तस्य अभिप्रायः वर्तते किमेव एवमेव एतत् सूर्यः अस्तमिते आदित्ये इति पृच्छति। अस्तमिते सम्यगेव लोके यावत्पर्यन्तं सूर्यप्रकाशो वर्तते तावत्पर्यन्तं सूर्यस्य प्रकाशं साहाय्यत्वेन स्वीकृत्य लोकाः स्वकीयकर्मसु प्रवर्तन्ते निवर्तन्ते च। अस्तमिते आदित्ये अतः किं ज्योतिः अयं पुरुषः इत्यस्य आदित्य ज्योतिः इति समाधानं न भवितुमर्हति। पुनः अस्तमितेऽपि आदित्ये अस्तमितेऽपि आदित्ये पुरुषस्य व्यवहारः अस्ति वा न वा? अस्ति। अतः तदेव पृच्छति। परन्तु इदं किमर्थं वदति इत्युक्तौ आदित्यज्योतिः यथा देहेन्द्रियादिसङ्घाताद् विलक्षणः तद्वत् अत्र अन्ततो वक्ष्यमाणः वक्ष्यमाणं यदात्मज्योतिः तदपि देहेन्द्रियादिसङ्घाताद् विलक्षणम् इति वक्तुमेव आदित्यज्योतिः इत्युक्तम्। प्रकरणात् इतोपि स्पष्टम् अवगम्यते। एवमेव एतत् याज्ञवल्क्यं वदति भवदुक्तं समीचीनमेव इति वदति। परन्तु भवदुक्तं एवमेव एतत् भवदुक्तं समीचीनमेव अस्ति। परन्तु सूर्ये अस्तमिते आदित्ये देहेन्द्रियादिसङ्घातरूपस्य मानवस्य केन ज्योतिषा व्यवहारो भवति? रात्रावपि देहेन्द्रियादिसङ्घातरूपस्य पुरुषस्य व्यवहारः अस्ति वा न वा? अस्ति। आदित्यज्योतिषा इति भवता समाधानमुच्यते चेत् रात्रौ व्यवहारो न स्यात्। मया अत एव प्रश्नस्य आशयः कः अभिप्रायः उक्तः? करचराद्यवयवैः चक्षुरादि इन्द्रियैः देहेन्द्रियादिसङ्घातः यः पुरुषः केन ज्योतिषा व्यवहरति इत्युक्तं। व्यवहारे का साधनीभूतज्योतिः उत्कृष्टः आदित्यः इत्युक्तं। तत् प्रातः कथञ्चित् सङ्गमयितुं शक्यते चेत् चन्द्रमास्य ज्योतिर्भवति। रात्रिसमये चन्द्रः प्रकाशमानो भवति। प्रकाशमानः लोकव्यवहारार्थं कारणीभूतो भवति। अतः चन्द्रमाः अस्य ज्योतिर्भवति इति द्वितीयं समाधानम् उक्तम्। पुनः झटिति तत्रापि पूर्वोक्ताः युक्तयः न सन्धेयाः। प्रश्नश्रद्धा अस्तमिते चन्द्रमसि चन्द्रस्यापि अस्तमयो भवति। किञ्चित् काल अमावास्यायां क्रमेण न दृश्यते। ततः अस्तमिते चन्द्रमसि अग्निरेवास्य ज्योतिर्भवति इत्युक्तम्। अतः अटव्यां किं कुर्वन्ति? यदा पूर्णिमायां रात्रौ बहिर्गमनावसरे चन्द्रमसः या ज्योत्स्ना भवति तया ज्योत्स्नया लोकाः व्यवहरन्ति। यस्मिन् दिने चन्द्रमसः कौमुदी ज्योत्स्ना नास्ति तस्मिन् समये रात्रौ व्यवहारं कर्तुं किं कुर्वन्ति? हस्ते अग्निं कागडा इति वदन्ति तत् स्वीकृत्य बहिर्गच्छन्ति। तदाधारेण कृत्यम् अग्निरेवास्य ज्योतिर्भवति। दीपादि सहायं स्वीकृत्य लोकाः व्यवहरन्ति। न दीपादि अर्थात् दीपादय अस्तमिते चन्द्रमसि दीपादयः लोकव्यवहारार्थं कारणीभूताः भवन्ति। परन्तु दीपादिकं तु तैलाधीनं। यदा तैलं समाप्तं तदा दीपमपि समाप्तं। दीपोऽपि समाप्तो भविष्यति। दीपादयः अपि किं तैलाधीनाः। यदा तैलं समाप्तं तदा दीपादिकमपि समाप्यते इति कृत्वा अस्तमिते अग्नौ किं ज्योतिरयं पुरुषः इति पृष्टे वागेवास्य ज्योतिर्भवति इति याज्ञ। वागेवास्य ज्योतिर्भवति। वाक् शब्दव्यवहार इदं लोकप्रसिद्धम्। अन्यथा अत एव अन्धकारे किं कुर्वन्ति? प्रथमं शब्दं कुर्वन्तः एवं बहिर्गच्छन्तः जब आप अंधेरे में जाते हैं क्या करते हैं? शब्द करके जाते हैं। शब्दं कुर्वन् गच्छति खलु। अत्र हस्ते
कागड़ा अस्ति चेत् दीपादिकम् अस्ति चेत् दीपं दर्शयति अन्यथा दीपोऽपि नास्ति चेत् सः किं करोति शब्दं कुर्वति शब्दकरणेन वस्तु दृश्यते वा न दृश्यते परन्तु तत्र यत् सर्पादिकमस्ति तद् अपसरति इति तस्य इदमस्ति तदेव अनुभवं वदति वागेवास्य ज्योतिर्भवति परन्तु सः कदाचित् मूकः कदाचित् शब्दं न कृतवान् तर्हि अस्तमिते शब्दे शब्दग्रहणं यदा नास्ति स्वापादिषु अथवा इदानीं जाग्रतावस्थायां भवद्भिः शब्दः इति साधनं वक्तुं शक्यते स्वप्नावस्थायां सुषुप्त्यवस्थायां तु शब्दः साधनम् इति वक्तुं न शक्यते तस्याम् अवस्थायामपि जीवस्य ज्योतिरपेक्षते खलु स्वप्नावस्थायामपि अयं व्यवहारं करोति खलु तत्र तु शब्दो नास्ति मम शब्दस्तु नास्ति खलु मम प्रसिद्धः यः शब्दः सः तत्र नास्ति इति कृत्वा वागेवास्य ज्योतिः इत्यपि वक्तुं न शक्यते खलु इति पृष्टे अवगतं वा शब्दादिग्रहणं यदा नास्ति स्वापादिषु परन्तु स्वप्नावस्थायां जागृतावस्थावत् व्यवहारः दृश्यते परन्तु अस्मदीय मम शब्दस्तु तत्र नास्ति इति पृष्टे तदा वदति आत्मैवास्य ज्योतिर्भवति इति इदं वक्तुमेव इदं प्रकरणम् आरब्धम् आत्मैवास्य ज्योतिर्भवति इति उक्तम् अत्र आत्मप्रकाश एव आत्मप्रकाशम् आधारीकृत्यैव स्वप्नव्यवहारः चलति इदानीं किं कृतम् आत्मैव ज्योतिर्भवति इति आत्मैव ज्योतिर्भवति इति इदानीं प्रकरणम् आरब्धम् आत्मैव इदं वक्तुमेव इदं प्रकरणम् कुतः पश्यतु एतावत्पर्यन्तं सर्वस्मिन्नपि व्यवहारे आत्मव्यतिरिक्तं ज्योतिः स्वीकृत्य अनेन ज्योतिषा व्यवहारः अनेन ज्योतिषा व्यवहारः अनेन ज्योतिषा व्यवहारः इति कल्पितं वर्तते परन्तु एकं स्थलमस्ति स्वप्नरूपम् तत्र बाह्यं ज्योतिः किमपि कार्यं न करोति न आदित्यः नापि चन्द्रमाः नापि कुतः मम नेत्रं पिहितं वर्तते भोः तत्र आदित्यं ज्योतिः चन्द्रमा ज्योतिः अग्निर्ज्योतिः एवं वाग् ज्योतिः किमपि नास्ति परन्तु सर्व जागृतावस्थायां यथा व्यवहारः तथा तदपेक्षया अधिकः व्यवहारः चलति अतः तत्रापि किञ्चित् ज्योतिरस्ति अतः एतदभावेपि व्यवहारो भवति चेत् व्यवहारार्थम् इदं कारणं न इति अवगतम् खलु एतत् शृणोति वा एतदभावेपि श्रूयते वा श्रूयते एतदभावेपि एतदभावेपि मनुष्यस्य नाम पूर्वोक्त ज्योतिषः अभावेपि अयं व्यवहारः चलति चेत् पूर्वोक्त ज्योतिषः पूर्वोक्ता या ज्योतिः सा ज्योतिः कारणं नास्ति इति अवगतं खलु आदित्य ज्योतिषः अभावेपि कार्यकारणभावः कथं निश्चीयते अव्यभिचारात् निश्चीयते परन्तु इदानीं स्वप्ने एतेषां सर्वेषां व्यभिचारो जातः इति कृत्वा एतेषां सर्वेषां ज्योतिषां कारणत्वं नास्ति इति अवगतम् अतः यथा स्वप्नावस्थायां भवता अन्ततो गत्वा आत्मैव ज्योतिषा व्यवहारः कल्पनीयः तदेव ज्योतिः सर्वत्र व्यवहारे कारणमिति सिद्ध्यति एव कार्यकारणभावः अव्यभिचरितः वक्तव्यः अतः तद् स्वीकृत्य स्वप्नम् आधारीकृत्य जाग्रतावस्थायामपि आत्मैव ज्योतिषा अयं व्यवहरति कुतः सूर्यस्यापि ज्योतिषः स्वकीया या आत्मज्योतिः यद् आत्मज्योतिः तदा खलु सः व्यवहरति तदेव अतः अस्य प्रकरणस्य को अभिप्रायो जातः यदा स्वप्नावस्थायां व्यवहारार्थं भवद्भिः आत्मप्रकाश एव कारणमिति कल्पनीयं जाग्रतावस्थायामपि तदेव कारणमिति पर्यवस्यति इति समाधानं वदति
अवगतं वा? आम् आचार्य। इदं समीचीनम्। इदानीं कदाचित् ध्यानं करोति, मेडिटेशन्, ध्यानं यदा करोति तदा इष्टदेवता दर्शनं भवति। ध्याने इष्टदेवता दर्शनं कथं भवति? नेत्रं विहितमेव मेडिटेशन् मध्ये अस्ति। तत्र यदा अहं चक्षुर्व्यापारं न करोमि, चक्षुषा दर्शनं नाम किं? चक्षुर्व्यापारः। परन्तु ध्याने इष्टदेवता दर्शनं भवति। तत् कथं? लोके नेत्रे यस्य नेत्रे पिहिते तस्य दर्शनं दृष्टं वा? परन्तु मेडिटेशन् मध्ये नेत्रयोः पिधानं करोति, तथा इष्टदेवता दर्शनं भवति। तत् कथं? तत्र आत्मज्योतिरेव कारणम्। आत्मज्योतिरेव कारणम्। अतः आत्मज्योतिषम् अन्तरा अन्य आत्मज्योतिः अन्तरा द्वितीयं वस्तु तत्र उपपादयितुमेव न शक्यते। कुतः? वस्तुप्रकाशकम् अन्यं नास्ति एव तद्। तदेव तद् ध्यानदशायाम् इष्टदेवता दर्शनं यद्वर्तते तद् आत्मज्योतिमूलकमेव सम्पद्यते। किञ्च सुषुप्तिदशायाम् इदानीं स्वप्नावस्था जाता, ध्यानावस्था न जाता, इदानीम् अन्यदुच्यते सुषुप्त्यवस्था। सुषुप्त्यवस्थानन्तरं वयं किं वदति? सुखमहमस्वाप्सं न किञ्चिदवेदिशम् इति वदति। सुखमहमस्वाप्सं न किञ्चिदवेदिशम् इति। पश्यतु, सुषुप्त्यवस्था नाम का? भवतां इन्द्रियैः करणभूतैः बाह्यः यः व्यवहारः कृतः सः जाग्रदवस्था इत्युच्यते। यदा इन्द्रियाणि श्रान्तानि भूत्वा उपरतानि भवन्ति तदा अंतःकरणं मात्रं मनोमात्रं यत्र कार्यं करोति तत्र स्वप्नावस्था इत्युच्यते। यदा इन्द्रियम् अर्थात् कः? इन्द्रियाणि मनश्च यत्र कार्यं करोति सा जाग्रदवस्था। इन्द्रियाणि यदा कार्यं न कुर्वन्ति मनोमात्रं कार्यं करोति तदा स्वप्नावस्था। यस्यावस्थायां मनः इन्द्रियम् उभयं कार्यं न करोति तदा तृतीयं किमस्ति? सुषुप्त्यवस्था इत्युच्यते। सुषुप्त्यवस्थायां मनः नास्ति, इन्द्रियाण्यपि न सन्ति, परन्तु उत्थाय किं? सुखमहमस्वाप्सं न किञ्चिदवेदिशम् इति वदति। तत्र इन्द्रियाणि न सन्ति, मनः नास्ति, परन्तु अहं सुखमस्वाप्सम् इति अनेन कथं गृहीतम्? अनेन गृहीतुं मनः नास्ति खलु, इन्द्रियाणि न सन्ति, मनो नास्ति। तो उत्थाय किं वदति? सुखमहमस्वाप्सं कथं वदति? किमपि ज्ञानसाधनसामग्री नास्ति, तथापि अयम् एवम् अभिलपति। तेन ज्ञायते आत्मज्योतिषा एवं वदति। तत्रापि किञ्चित् ज्योतिरस्ति, तेन ज्योतिषा एवं व्यवहरति। साक्षिरूपः कश्चन अस्ति। ध्यान सुषुप्त्यादि व्यवहारेषु ज्योतिस्वरूपः आत्मा एव देहेन्द्रियादि संघात व्यतिरिक्तः कश्चन वर्तते, सः एव एतादृश व्यवहारस्य कारणम् इति अवश्यम् अवगन्तव्यम्। किञ्च इदम् आत्मज्योतिः यद्वर्तते तद् आदित्यादिज्योतिरपेक्षया विलक्षणम्। स्वप्नदर्शनात् कुतः स्वप्नदर्शनं वर्तते खलु? स्वप्नदर्शनं जाग्रतदर्शनापेक्षया विलक्षणमेव खलु? विलक्षणम्। यतः अहं स्वप्नदर्शनं पश्यामि, स्वप्नं पश्यामि, केचन लोकायतिकाः चार्वाकाः किं वदन्ति? शरीरमेव आत्मा इति वदन्ति। शरीरमात्मा इति येन उच्यते तेन अवश्यं स्वप्नावस्था निरूपयितुं न शक्यते। कुतः? तस्याम् अवस्थायां स्थूलशरीरं तु नास्ति। स्थूलशरीरं तु कार्यं न करोति, परन्तु अहम् अनुभवामि इति कृत्वा स्वप्नदर्शनादेव स्थूलशरीरः आत्मा न इति अवगतमस्ति। यतः सर्वस्यापि मनुष्यस्य स्वप्नदशा इति वर्तते।
तेनैव स्थूलशरीरम् आत्मा न इति। परन्तु भवतु स्थूलशरीरम् आत्मा न भवति चेदपि इन्द्रियाणि आत्मा भवतु इति चेत् अहम् इन्द्रियं चेत् आत्मा, परन्तु तस्य यदा इन्द्रियाणि कार्यं न करोति स्वप्नावस्थायां तत्रापि अहं पश्यामि, अहं शृणोमि इति स्वप्नेपि एतादृश्यः प्रतीतयः भवन्त्येव इति कृत्वा यदा इन्द्रियं कार्यं न करोति तदा पश्यामि इति व्यवहारः अस्ति चेत् इन्द्रियम् आत्मा कथं भवति? अतः स्वप्न एव परीक्षणीयः। अतः इन्द्रियमपि आत्मादिकं न भवेत्, इन्द्रियादि चक्षुरादिरपि आत्मा न भवितुमर्हति। अतः देहेन्द्रियादिसङ्घातव्यतिरिक्तः एव कश्चन आत्मा इति अवश्यं स्वीकर्तव्यम्। इदं किम् एतदर्थं श्रुत्युपदेशोऽपि नापेक्षते। देहेन्द्रियादिव्यतिरिक्तः इति स्वप्नावस्था परिशील्यते चेत् अवश्यं देहेन्द्रियादिविलक्षण एव आत्मा, देहेन्द्रियादि संघात विलक्षण एव आत्मा इति किंचित् आलोच्यते। स्वप्नं दृष्ट्वा स्वप्नं परिशील्यते चेदेव सिद्ध्यति खलु। अतः देहेन्द्रियादि संघात व्यतिरिक्तः कश्चन आत्मा प्रसिद्ध्यति इत्यत्र अवश्यं लोकव्यवहार एव प्रमाणं वर्तते। तत्र आत्मज्योतिषा एव इदं सर्वम् अयं सर्वोऽपि व्यवहारः चलति इति त्वया अवश्यम् अङ्गीकर्तव्यम् इति याज्ञवल्क्येन उपदिष्टमस्ति। भवतु किञ्चित् मध्ये नैयायिकपक्षस्य खण्डनं करोति। नैयायिकाः किं वदन्ति? नैयायिकानां पक्षे तेषां वादः एवं वर्तते। नैयायिकस्य आत्मा कदाचित् जडः, कदाचित् आत्मा सर्वत्र तेषां जडः। तत्र ज्ञानरूपः गुणः आगच्छति गच्छति आगच्छति गच्छति इति कृत्वा मध्ये मध्ये सः चेतनो भवति इति। तथा अस्माभिर्नाङ्गीक्रियते। कुतः? एवम् उपयन्नपयन् धर्मः विकरोति हि धर्मिणम्। अवगतं वा? उपयन्नपयन् धर्मः विकरोति धर्मिणम्। कदाचित् ज्ञानम् आगच्छति गच्छति आगच्छति गच्छति आगच्छति गच्छति इत्युक्तौ यत्र आगच्छति यस्मिन् आगच्छति सः नश्यति एवं वदति। अतः नैयायिकानां पक्षः अत्र न स्वीकर्तव्यः इति। श्रुति अन्तर्ज्योतिः पुरुषः। हलो अत्र इदानीम् अत्रैव स्थापयामः। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।